नारायणीयं दशक 10 श्लोक 7 and 8 तस्यात सर्ग रसिकस्य मरीचिरत्रिः स्तत्राङ्गिरा क्रतु मुनि पुलः पुलस्त्यः सागे तावत्तु यावत्तु पुलस्त्यः अंगाद जायत भृगुश्च वसिष्ठ दक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः तस्यात सर्गरसिकस्य मरीचिरत्रिः स्तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अंगादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्माधिकान बिसृजन्नत कर्दमं च वाणीं विधाय विधिरङ्गज संकुलो भूत् त्वद्बोधितैः सनक दक्ष मुखैस्तनोजैः ರು ಬದಲು ಸನೋಜೈಃ ಉ ಅಂತ ಬರ್ಕೋಬೇಕು ಉದ್ಬೋಧಿತಶ್ಚ ವಿರರಾಮ ತಮೋ ವಿಮುಂಚನ್ ತಸ್ಯಾತ ಸರ್ಗರಸಿಕಸ್ಯ ಮರೀಚಿರತ್ರಿಃ ಸ್ತತ್ರಾಂಗಿರಃ ಕ್ರತುಮುನಿಃ ಪುಲಃ पुलस्यः 8th श्लोक धर्माधिकान विसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गज संकुलो भूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उरुद्बोधितश्च विरराम तमो विमुञ्चन् तस्यात सर्गरसिकस्य मरीचिरत्रिः स्तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अंगादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्माधिकान विसृजन्नत कर्दमं च वाणीं विधाय विधिरङ्गज संकुलो भूत् त्वद्बोधितैः सनकदक्षमुखैस्तनोजैः उरुद्बोधितश्च विरराम तमो विमुञ्चन्।